ॐ अथ चर्चस्त्वो द्वितीयः। ॐ नमस्त्रिपुरसुन्दर्यै। आनन्दसुन्दरपुरन्दरमुक्तमाल्यं मौलोहठेन निहितं महिषासुरस्य पादाम्बुजं भवतु मे विजयाय मञ्जुमञ्जीरसिञ्जितमनोहरम् अम्बिकायाः। सौन्दर्यविभ्रमभुवो भुवनाद्यपत्यसम्पत्तिकल्पतरव त्रिपुरे जयन्ति एते कवितं कुमुदप्रकार अवबोधपूर्णेन्दवस्त्वयि जगज्जननी प्रणामः। देवि सुतुतिव्यतिकरे कृतबुद्ध्यास्ते वाचस्पतिप्रभृत्योऽपि जडी भवन्ति तस्मान्निसर्गजडिमा कथमोऽहमत्र स्तोत्रं तव त्रिपुरतापन्पत्नीकर्तुम्। माता तथापि भवतीं स्तुतिमहार्णवकर्णधारः स्तोतुं भवानि स भवचरणारविन्दभक्तिग्रहा किमपि मां मुखरीकरोति। सूते जगन्ति भवती बिभर्ति जागर्ति तत्क्षयकृते भवती भवानि मोहं भिन्नति भवती रुणधि लीलायितं जयति चित्रमिदं भवत्याः। यस्मिन्मनागपि नवाम्बुजपत्र गौरि प्रसादमधुरां दृशमादधासि तस्मिन्निरन्तरं अनङ्गशरावकीर्ण सीमिन्ति नयनसन्ततयः पतन्ति। पृथ्वीभुजोऽप्युद्दयनप्रवरस्य तस्य विद्याधरप्रणतिचुम्बितपादपीठः यच्चक्रवर्ती पदवीप्रणयः स एष त्वत्पादपङ्कजरजः कणजः प्रसादः। कल्पद्रुमप्रसवकल्पितचित्रपूजामुद्दीपितप्रियतमा मदरक्तगीतिं नित्यं भवानि भवतीमुपि वीणयन्ति विद्याधरः कनकशैलगुहागृहेषु। लक्ष्मीवशीकरणकर्मणि कामनीं नामाकर्षणवत्करेश्च सिद्धमन्त्रः नीरन्द्रमोहतिमिरच्छिद्रप्रदीपो देवि त्वदङ्घ्रिजनितो जयति प्रसादः। देवि त्वदङ्घ्रिरव रत्नभुवो मयूरवः प्रत्यग्रमोक्तिरुचो मुद्मुद्हन्ति सेवान्तिवत्करे सुरसुन्दरीणां सीमन्तसीम्नि कुसुमस्तवकायतं यैः मूर्ध्नि सुपुरुत्तु हिन्दीदीप्तिदीप्तं मध्ये ललाटम् अमर आयुधरश्मिचित्रं हिच्चक्रचुम्बिहुद्भुक्कणिरूपं ज्योतिरेतत् इदम् अम्ब तव स्वरूपं। रूपं तव सुफुरित् चन्द्रमरीचिगौरम् आलोकते शिरसि वागधिदैवतं यः निस्सीमसूक्तिरचराम् अमृतनिर्भरस्य तस्य प्रसादमधुरा प्रसरन्ति वाचः। सिन्दूरपांशुपटलाच्छिरुतामिव ध्यां त्वत्तेजसा जतुरस्नपितामिवोर्वीं यः पश्यति क्षणमपि त्रिपुरे विहाय वीणां मृडानि सुदृशस्तम् अनुद्रवन्ति। मातार्मुहूर्तम् अपि यः स्मृतिस्वरूपं लाक्षारसप्रसरतन्तुनिभं भवत्यः ध्यायन्ति अनन्यमनसः अनङ्गतप्तः प्रद्युम्नसीम्नि सुभगत्वं गुणं तरुण्यः। यो अयं चकास्य गगनार्णवरत्नमिन्दुर्यो अयं सुरासुरगुरुः पुरुषः पुराणः यद्वामम् अर्धम् अन्धकसूदनस्य देवि त्वमेव तदिति प्रतिपादयन्ति। इच्छा अनुरूपम् अनुरूपगुणप्रकर्षं सङ्कर्षणि त्वमनुसृत्य यदा बिभर्षि जायेत स त्रिभुवनैकगुरुः तदानीं देवः शिवोऽपि भुवनत्रयसूत्रधारः। रुद्राणि विद्रुममयीं प्रतिमामिव त्वां ये चिन्तन्ति अरुणकान्तिम् अनन्यरूपां तानेति पक्षिमलदृशः प्रसभं भजन्ते कण्ठावसक्तमृदुबाहुलताः तरुण्यः। त्वद्रूपम् उल्लसितदाडिं पुष्परक्तम् उद्भावयेन्मदनदैवतम् अक्षरं यः तं रूपहीनम् अपि मन्मितनिर्विशेषम् आलोकयन्ति उरुन्नितं भरा तरुण्यः। ध्याता असि हेमवति येन हिमांशुरश्मिमाला अमलदितुरकल्मषमानसेन तस्याविलम्बमनवध्यम् अनल्पकल्पे दिनैः सृजसि सुन्दरि वाग्विलासम्। आधारमारुतनिरोधवशेन येषां
सिन्दूररञ्जित सरोज गुणानुकारी तीव्रं हृदि स्फुरति देवी वपुः तदीयं ध्यायन्त्य तानि सिमिहित सिद्धिसाध्यः त्वामेन्द्वीमिव कलामनुभालदेशम् उद्भासित अम्बरतलाम् अवलोकयन्तः सद्यो भवानि सुधयाः कवयो भवन्ति त्वं भावनाहति धियां कुलकामधेनुः त्वां व्यापनीति समना इति कुण्डलीति त्वां कामनीति कमलेति कलावतीति त्वां मालिनीति ललित्ये पराजितेति देवी स्तुवन्ति विजयेति जयेति उमेति ये चिन्त्यन्ति अरुणमण्डलमध्यवर्ती रूपं तवाम्ब नवयावकपङ्कपिङ्गं तेषां सदैव कुसुमायुद्धबाणभिन्नः वक्षास्थला मृगदुशो वशगा भवन्ति उत्तप्त हेमरुचिरे त्रिपुरे पुनीः चेतश्चिरन्तनं मनग औगवनं नुनीः कारागृहे निगडबन्धनपीडितस्य तत्संस्मृतौ झटिति मे निगडास्तृटन्तु शर्वाणि सर्वजनवन्दितपादपद्मे पद्मच्छदच्छविविडम्बितनेत्रलक्ष्मि निष्पापमूर्तिजनमानसराजहंसि हंसि त्वामापदम् अनेकविधां जनस्य त्वत्पादपङ्कजरजः प्रणिपातपूतैः पुनैरल्पमतिभिः कृतिभिः कवीन्द्रैः शीर्षपाकरदुकूलहिमावदाता करैपि वापि भुनत्रतये अपि कीर्तिः त्वद्रूपैकनिरूपणप्रणयिता बन्धो दृशोस्तद्गुणग्रामाकर्णनिरागिता श्रवण्योस्तत्संस्मृति चेतसि त्वत्पादर्चनचातुरी करयुगे त्वत्कीर्तनं वाचि मे कुत्रापि त्वदुपासनव्यसनिता मे देवी मा शाम्यतु उद्यामकाम परमार्थ सरोज षड्चण्ड चण्ड दुतुमुपाशत षट्प्रकारां मोहदीपेन्द्र कदनोद्योतबोध संलीला गुहां भगवतीं त्रिपुरां नमामि गणेशवटुकुसुताश्रित सहायकामन्विता सुमर अरिवर विष्टरा कुसुमबाण बाणैर्युता अनङ्गकुसुमादिभिः परिवृत्ता च सिद्धैत्रिभिः कनवमन्मध्यगा त्रिपुरसुन्दरी पातु नः यः स्तोत्रम् एतदनुवासरम् ईश्वरायः श्रेयस्करं पठति वा यदि वा शृणोति तस्येप्सितं फलति राजाभिरीड्यते असौ जायेत स प्रियतमो हरिक्षेणानां ब्रह्मेन्द्र रुद्र हरिश्चन्द्र सहस्रश्म सुकन्दिपाशन हुताशन वन्दितायै वागीश्वरि त्रिभुवनेश्वरि विश्वमातारन्तर्बहिश्च कृत्संस्थये नमस्ते इति श्रीपञ्चस्तव्यां चर्चस्त्वः द्वितीयः।